अथ माहेश्वराणि सूत्राणि आ इ उन ऋलृक ए ओंग ऐ औच हयवरट लण यमगणनम जभै घड़दश जबगड़दश ख फ छ ठ त चटतव कपै शश सर हल इति माहेश्वराणि सूत्राणि। अथ अष्टाध्यायी सूत्रपाठः। चतुर्थोऽध्यायः चतुर्थः पादः। वैष्णवी भगिनी वदति वा? वदन् प्राग्वहतेष्ठक् प्राग्वहतेष्ठक् तेन दीव्यति खनति जयति जितम् तेन दीव्यति खनति जयति जितम् तेन दीव्यति खनति जयति जितम् संस्कृतम् संस्कृतम् कुलत्थ कोपधादन कुलत्थकोपधादन तरति गोपुच्छाठै गोपुच्छाठै नौद्व्यचष्ठन् चरति आकर्षात् आकर्षात् पर्पादिभ्यष्ठन् स्वगणाठै च वेतनादिभ्यो जीवति वस्नक्रयविक्रयाठन् आयुधाच्छ हरत्युत्संगादिभ्यः भस्त्रादिभ्यष्ठन् विभाषा विवधवीवधात् अण्कुटिलिकायाः निर्वृत्तेक्षद्यूतादिभ्यः क्तेर्मं नित्यम् अपमित्ययाचिताभ्यां कक्कनौ अपमित्ययाचिताभ्यां कक्कनौ संसृष्टे चूर्णादिनिः लवणाल्लुक् मुद्गादन व्यञ्जनैरुपसिक्ते ओजस्सहोम्भसा वर्तते
ओजस्सहोऽम्भसा वर्तते ओजस्सहोऽम्भसा वर्तते तत्प्रत्यनुपूर्वमीपलोमकूलम् तत्प्रत्यनुपूर्वमीपलोमकूलम् परिमुखं च परिमुखं च प्रयच्छति गर्ह्यम् प्रयच्छति गर्ह्यम् कुसीददशैकादशात्ष्ठञ्ष्ठचौ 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 उञ्छति उञ्छति रक्षति रक्षति शब्ददर्दुरं करोति शब्ददर्दुरं करोति पक्षिमत्स्यमृगान् हन्ति पक्षिमत्स्यमृगान् हन्ति परिपन्थं च तिष्ठति परिपन्थं च तिष्ठति माथोत्तरपदपदव्यनुपदं धावति माथोत्तरपदपदव्यनुपदं धावति आक्रन्दाष्ठं च आक्रन्दाष्ठं च पदोत्तरपदं गृह्णाति पदोत्तरपदं गृह्णाति प्रतिकण्ठार्थललामं च प्रतिकण्ठार्थललामं च धर्मं चरति धन्यवाद वैष्णवी भगिनी धन्यवाद These sutras are quite easy. Fourth adhyaya, fourth pada are very easy. By heart manakya, these are very easy sutras. There are no complications in 4. Recitation also from we can tell fully the first class itself. Very good. So now who all wants to chant? Okay. Today the interface of GoToWebinar has changed. GoToMeeting has changed, and I think it's a new interface that all of you are having. I also didn't have any clue about what the interface would be, but this is the first time I am having this kind of an interface in GoToMeeting. From Friday it has changed completely. The interface is changed. It is more like Zoom now. Anyway, the same changes is it there? You are also seeing the same changes? Okay. So, but it is intuitive, and I think we can all figure out where what is. I'm sure we can figure out. Okay, now who wants to chant? This conference will now be recorded. That raise hand, I just want to, I was just checking whether raise hand button is there. Is it there? Janaki Bhagini, are you able to find that raise hand button, or you have to write in the chat only? Now that they have changed the interface, I'm just thinking if that raise hand button is there in GoToMeeting. There is no raise hand button. There is no raise hand button. Okay. So then it is the same old system, just that they have put here and there, they have changed it. They have changed the places where things are there. Okay. So people who want to chant can reach out to me through the chat. Venkateswaran Gopala, sir, you can chant. Venkateswaran Gopala, you can chant, sir. चतुर्थोऽध्यायः द्वितीयपादः 101 to 121. Okay, sir. Please chant, sir. Please show me this.
स्टार्ट सर. 101. तेन प्रोक्तं तित्तिरवरतन्तु कंटिको काक्षण. Is it, sir? काश्यप कौशिकाभ्यां ऋषिभ्यां निनिः कलापि वैशम्पायनान्ते वासिभ्यश्च पुराण प्रोक्तेषु ब्राह्मण कल्पेषु शौनकादिभ्यश्छन्दसि कटचरकाल्लुक् कलापिनोन् चगलिनो धिनुक् पाराशर्य शिलालिभ्यां भिक्षुनटसूत्रयोः कर्मन्दृक शाश्वादिनिः तेनैकदिक् तसिश्च उरसो यश्च कृते ग्रन्थे उपज्ञाते कृते ग्रन्थे कुलालादिभ्यो वै संज्ञाया. The screen is moving here and there. That is why I get samnyayam kulaladibhyo vai. Okay. Shudra Brahmara Vatara Pada Padai Tasyedam Tatadyate Pat. It's little bit lower. Patra Purvadaya Patradvaryu Parishadascha Kalasiratak Dvandvagun Vaira Maitunika-yoho Gotra Charanagui Sanganga Lakshaneshwanya Niyamana Shakaladva Chando Gaupika Yagika Bahvachana Natnyayaha Bahvricha Natagyayah. Sorry. Bahvricha Nataragyayah Nadandamanavanте Vasishu Raivatikadibhyascha Kaupinjala Hasti Padadhane Atar Vadikasye Kalopascha Tasya Vikaraha Avayavecha Pranyoshadi Vikshebhyaha Bilvadibhyone Opadacha little bit Trapajatuno Shuk Oranye Trapu Jatuno Orai Anudatta Descha Palashadibhyo va. Tavadev sir. धन्यवादः. Anybody 3-1 third अध्याय प्रथम पाद? Anybody has Shravan, where is Shravan? तृतीय अध्याय प्रथम पादं पण्णिरुक्केला? பண்ணிருக்கோம். சந்த ரெக்கார்டிங் கேட்டு சந்த பண்ணு. ஓகே, பண்ணிருக்கேளா? சரி. ஓகே, இப்போ என்ன சொல்ல போறேன்? 4வது அத்தியாயம் 2வது பாதம் 80 ன்னு சொன்னோம். 4 to 80. ஓகே. आरंभं करोतु. वरदादिभ्यश्च शर्करायावा खर्चौजा नद्यां मधुप मध्वादिभ्यश्च कुमुदनवेदसेभ्योन्मधुप नक्षाणाद्वलच शिखायावलच उत्तरादिभ्यश्च नरादीनां गुप्त शेषे राष्ट्रावारवाराद्धकौ
ग्रामाद्यखयौ कत्र्यादिभ्यो नगै पुलक्षेदेवाभ्यश्वास्यन्मारेषु नद्यादिभ्यो नगै दक्षिणारक्षात्पुरसरस्यके कामिष्यास्पदे रङ्कोरमनुष्येन च युग्रामावदत्तबीजोयते कन्धायाख्यते मन्नौवक अव्ययाख्यते एषमोऽह्यश्वतोऽन्यकरस्य धीररूप्योत्तरपदारण्यौ दिक्पूर्वकरारण्यायान्या मद्रेभ्योऽन्य उदीच्य ग्रामाच्च भक्वजोन्दोदात्तात् प्रथमोत्तरफलपद्यानिकोपधानन् कण्वादिभ्यो भोक्ते इयश्च नद्यजप्राच्य भरतेजो वृद्धाच्च भवतर्क्षकौ काच्यादिव्यक्थैथौ वाहीकग्रामेभ्यश्च विभाषोऽशीनरेषु गोमदेशेखै वृद्धात्पादान् धन्वयोपदाद्वै प्रस्थपुरवान्ताश्च रोगधेयो प्राणा जनपदनवदभ्योश्च अविर्बुधादविप्रभुवचनविधयात् कच्छामि वक्त्रवर्तोऽन्तः धूमादिभ्यश्च नगरात् महोदय अस्तु धन्यवादः। नेक्स्ट यार कल्याणी कल्याणी सर 3.2.1 सर कर्मण्यन भावामश्च आतोनुपसर्गे कः सुपिस्थः कुन्दशोकयोः परिमृजापनुदोः प्रेदाज्ञः समिख्यः गापोष्टक हरतेरनुद्यमने च वयसि च आङ्गिताच्छील्ये अर्हः अर्हः स्तम्भकर्णयोरमिजपोः शमिधातोः संज्ञायाम् अधिकरणे शेतेः चरेष्टः भिक्षासेनादायेषु च पुरोग्रतोग्रेषु सर्तेः पूर्वे कर्तरि कृयो हेतुताच्छील्यानुलोम्येषु दिवा विभा निशा प्रभा भास्करान्तानन्तादि बहुनान्दी किं लिपि लिपि बलि भक्ति कर्तृचित्र क्षेत्र संख्या जंघा बाहव हर्यत् तद्धनुररुषु। That's all, sir. धन्यवादः। वेरि गुड्। अस्तु इदानीं अद्य अत्रैव स्थगनं कुर्मः। Screen is moving fast in Janaki Bhagini uktavati. That is because there is some, the screen is now looking small. Okay, I will try next time to move it slowly. Okay. येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। धन्यवादाः सर्वेभ्यः। राम राम राम। श्वः पुनर्मिलामः। धन्यवादः महोदय। श्वः मिलामः। चतुर्थाध्यायस्य चतुर्थपादसूत्राणाम् अभ्यासं कर्तुं श्वः मिलामः। अस्तु।